ओम मुनित्रयं नमस्कृत्य सूक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। नमः सर्वेभ्यः श्रोतृभ्यः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र वैदिकप्रक्रियायां षष्ठम् अध्यायं पठन्तः स्मः। अध्यायस्यास्य अस्माकं क्रमे चतुर्थः तत्र पाठः गतपाठः प्रवृत्तः। अस्मिन् चतुर्थे पाठे तत्र सर्वादौ वयं सूत्रं पठितवन्तः। मन्त्रे सोमाश्वेन्द्रियविश्वदेव्यस्य मतौ इति। तत्र सोमादीनां दीर्घः भवति मन्त्रे नाम वेदे मतुप्रत्यये परतः। अश्वावतीं सोमावतीम् इन्द्रियावान्मदिन्तमः विश्वकर्मणा विश्वदेव्यावता इमानि क्रमशः उदाहरणानि अत्र साधितानि। ततः ओषधेश्च विभक्तावप्रथमायाम् इति अग्रिमं सूत्रम् अस्माभिः पठितम्। ओषधिशब्दस्य दीर्घः भवति प्रथमाविभक्तिं विहाय अन्याः विभक्तयः यदा परतः भवति वेदविषये गम्यमाने। दीर्घः स्यान् मन्त्रे इति उक्तं। यदोषधीभ्यः अदधात्योषधीषु इति दीर्घयुक्तं रूपमिदं दृष्टं। ततः सूत्रं पठितं ऋचितुनुघमक्षुतं कुत्रो ऋष्याणां तु इत्यादीनां दीर्घः भवति ऋग्वेदविषये गम्यमाने। दीर्घः स्यात् इत्युक्तम्। आतु न इन्द्र नु मर्तः उत वाघा स्यालात् मक्षू गोमन्तमीमहे भरता जातवेदसम् इति। ततः उक्तं तङिति थादेशस्य ङित्वपक्षे ग्रहणं तेन यः न शृणोतग्रावाणः ततः कूमनाः अत्रा ते भद्राः यत्रा नश्चक्रा उरुष्याणः इति इमानि उदाहरणानि क्रमशः अस्माभिः दृष्टानि साधितानि। ततः सूत्रं पठितम् इकः स्वञ् इति। तस्य ऋचिदीर्घः भवति कस्य इगन्तस्य कस्यचित् शब्दस्य इति पठितम्। अभीषुणः सखीनाम् इति तत्र उदाहरणं दृष्टम्। अभि इत्यत्र इकारस्य दीर्घः प्रकृतसूत्रेण दृष्टः। ततः स्वयः इति शः नश्च धातुस्थो ऋषुभ्यः इति पठिष्यमाणाभ्यां सूत्राभ्याम् अत्र षत्वणत्वव्यवस्था अपि ग्रन्थकारेण उक्ता। तदनन्तरं द्व्यचोतस्तिङः इति सूत्रं पठितं। मन्त्रे दीर्घः भवति तादृशस्य तिङन्तस्य यस्मिन् द्व्यच् द्वौ अचौ भवतः तत्रापि यः अकारः तस्य अकारस्य दीर्घः भवति। तत्र विद्माहि चक्राजरसम् इति उदाहरणं पठितम्। अनन्तरं सूत्रं पठितं निपातस्य च एवाहि ते एव इति निपातः वर्तते अतः तस्य दीर्घः एतेन भवति वेदे इति। ततः अन्येषामपि दृश्यते अन्येषामपि पूर्वपदस्थानां दीर्घः स्यात् पूरुषः दण्डादण्डि इति उदाहरणद्वयम् अत्र दृष्टं। ततः छन्दस्युभयथा नामि दीर्घः उभयथा नाम भवत्यपि नापि भवति इति भावः। अतः धाता धातॄणाम् इति बह्व्रजाः तैत्तिरीयास्तु ह्रस्वमेव पठन्ति ते तु तत्र धातॄणाम् इत्येव पठन्ति इति तत्र उक्तं। ततः वाशपूर्वस्य निगमे इति अग्रिमं सूत्रं पठितं। शपूर्वस्या च उपधायाः वा दीर्घः असम्बुद्धौ सर्वनामस्थाने परे इति सूत्रार्थः दृष्टः। ऋभुक्षाणम् इति रूपद्वयं साधितं। निगमे एव अर्थात् वेदे एव एषा व्यवस्था तत्र लोके तु न भवति। तत्र तु तक्षाणौ इति दीर्घः भवत्येव तक्षाणौ इत्यादिषु इति उक्तम्।
ततः जनितामन्त्रे इत्यनेन इडादौ त्रिचिणिलोपः निपातितः यो नः पिता जनिता इति वेदमन्त्रांशे जनिता इति उदाहरणं दृष्टं। तदनन्तरं शमिता यज्ञे इति सूत्रं पठितं। शमयिता इति अर्थः शमिता इत्यस्य उदाहरणस्य दृष्टः। उभयत्रापि णिलोपः निपातितः। उभयत्र नाम गतसूत्रेऽपि प्रकृतसूत्रेऽपि णिलोपप्रसङ्गः प्रकृते वर्तते इति। ततः युप्लुवोर् दीर्घश्छन्दसि इति अग्रिमं सूत्रम् अस्माभिः पठितं। ल्यपीत्यनुवर्तते इत्युक्तं यु अपि च प्लु अनयोः अङ्गभूतयोः दीर्घः भवति ल्यपि परतः वियूय विप्लूय इति उदाहरणद्वयं साधितं। ततः आडजादीनाम् इत्यत्र कश्चन विशेषः छन्दस्य विदृश्यते इति सूत्रेण उक्तः। अनजादीनाम् इत्यर्थः इत्युक्तं क्रियापदद्वयं तत्र अजादिव्यतिरिक्तस्य अर्थात् हलादेः अपि धातोः अडागम युक्तं क्रियापदद्वयं तत्र उदाहृतम् आनट् आवह नमाङ्ग्योगे इति पुनः अग्रे व्यवस्था स्मारिता। तद्विषये विशेषः उक्तः। बहुलं छन्दस्य माङ्ग्योगेऽपि अडाटौ न स्तः माङ्ग्योगेऽपि स्तः। जनिष्ठा उग्रः सहसेतुराय मा वह क्षेत्रे परबीजान्यवाप्सुः इति अत्र जनिष्ठा इत्यत्र अडागमः नास्ति लुङ् अस्ति चेदपि अवाप्सुः इत्यत्र माङायोगः नास्ति चेदपि प्रकृते तन्नाम माङायोगः अस्ति चेदपि अडागमः अस्ति। जनिष्ठा इत्यत्र तु माङायोगः नास्ति चेदपि अडागमः वा नास्ति इति विशेषः तत्र दृष्टः। गतपाठस्य अन्ते व्याख्यायाः पङ्क्तयः इत्थमासन्। जनिष्ठा इति जनेर्लुङ्थास् अडागमाभावः माङ्ग्योगेऽप्यडागममुदाहरति। माव इति वो युष्माकं क्षेत्रे भार्यायां परबीजानि परेषां बीजानि वीर्याणि मा अवाप्सुः उक्तानि मा भूवन्। वपेः कर्मणि लुङ् व्यत्ययेन परस्मैपदं च्लेः सिच् वदव्रजति वृद्धिः इदं काशिकानुरोधेन उदाहृतम्। अध्ययने तु वाप्सुरित्येव दृश्यते माङ्ग्यटस्तुदाहरणान्तरमन्वेषणीयम् इति एतावत् पर्यन्तः व्याख्याभागः च अस्माभिः गते पाठे तत्र पठितः। अयम् अस्मत्क्रमे तत्र वैदिकप्रक्रियायां षष्ठस्य अध्यायस्य चतुर्थः पाठः सम्पन्नः अभूत् गतपाठः। अधुना तावत् वैदिकप्रक्रियायां तत्र षष्ठस्य अध्यायस्य अस्माकं क्रमे पञ्चमः पाठः आरब्धः भवति। अग्रिमं सूत्रं पठनीयं वर्तते। तत्र सूत्रमुच्यते। व्याख्यात्रा इङ्गितं क्रियते इरयो। मूले पश्यामश्चेत् इरयोरे इत्यस्ति। तत्र इरयोः इति षष्ठीविभक्तेः द्विवचनान्तं भवति। रे इति लुप्तप्रथमाकं पदं भवति। बहुलं छन्दसि इत्यस्य अनुवर्तनं प्रकृते भवति। तत्र सूत्रार्थः ज्ञेयः। यद्यपि सूत्रार्थः स्पष्टः एव अस्ति इति कृत्वा स्पष्टत्वात् मूले नोक्तमेव किमपि। व्याख्याता किं कथयति पश्यन्तु। इरे इत्येतस्य रे आदेशः स्यात् छन्दसि। सम्यक्। तत्र वेदविषये इरे इति भवति, अपि च इरे इत्यस्य स्थाने रे इति आदेशः भवति इति वस्तुतः सूत्रस्य तात्पर्यम् अस्ति, सूत्रार्थस्य तात्पर्यम् अस्ति। अग्रे वयं विस्तरेण इदं नाम उदाहरणे अस्य स्पष्टतां प्राप्स्यामः। उदाहरणं किं साधनीयं? दध्रे इति मूले पश्यन्तु। प्रथमं गर्भं दध्रे आपः। व्याख्याता कथयति धायो लिटि झस्य नाम धा धातुः यः वर्तते तस्य लिटि परतः झस्य लिटस्तझयोरेशिरे च इति
इरेचि कृते रे भावः नाम इरेच् इति प्रत्ययः भवति केन लिटस्तयोरेच् इरेच् तस्य रे भावः नाम रे इति क्रियते द्वित्वादिकं कृत्वा दधरे दध्रे इति भवति एवं खलु इत्येव खलु लिटस्थयो धा इरे इति जायते खलु अभ्यासकार्यं कृत्वा दधा इरे प्रकृतसूत्रेण इरयो ये इत्यनेन रे इति आदेशः भवति दधा रे ततः आतोलोपेटि च इत्यनेन आकारस्य लोपे सति दध्रे दध्रे इति जायते खलु अग्रे कथयति किं कथयति ननु चात्र परत्वाद् रे भावे कृते अनजादित्वात् आलोपः न प्राप्तः इत्यतः आह रे भावस्येति आलोपः नाम आतो लोप इति च अनजादित्वं लभ्यते खलु अजादित्वं तस्य अपेक्षितं भवति खलु तस्मै सूत्राय रे इति कृतं चेत् तर्हि तु व्यञ्जनादित्वम् अर्थात् रेफादित्वं तत्र आयाति अतः कथम् इति चेत् तत्र उच्यते रेभावस्य आभीयत्वेन असिद्धत्वात् आलोपः नाम पूर्वत्रासिद्धं क्षन्तव्यः असिद्धवदत्राभात् समानाश्रये कर्तव्ये तदसिद्धं स्यात् अस्मिन् आभीये सम्यक् तच्च अस्माभिः पूर्वं विस्तरेण पठितम् अस्ति एव अतः आलोपः भवत्येव दध्रे इति सिद्ध्यत्येव इति भावः सम्यक् अधुना अग्रे कथयति नन्वेवमपि रेभावस्य एव क्रादिनियमादिडागमः प्राप्नोति न च रेभावस्य वैयर्थ्यं वैयर्थ्यं तु नास्ति खलु कृ सृ प्रभृतिषु चरितार्थत्वात् इत्यतः आह अत्रेति खलु क्रादिनियमः कः सः सर्वोऽपि अस्माभिः पूर्वं पठितः वर्तते कथयति अत्र रे शब्दस्य इति कृते पुनरपि रेभावः तदर्थञ्च सूत्रे द्विवचनान्तं निर्दिष्टम् इरयोरिति कथयति पुनः कथं पुनर्लाक्षणिकस्य रे शब्दस्य रे भावः भवति तदाह तदर्थञ्चेति द्विवचननिर्देशात् लक्षणप्रतिपदोक्तपरिभाषया न प्रवर्तते इति भावः लक्षणप्रतिपदोक्तयोः प्रतिपदोक्तस्यैव ग्रहणम् इति न्यायात् नाम इरयोरे इति इरयोः इति द्विवचनस्य अभिप्रायः कः रे इति शब्दे परतः इरयोस् इति कृत्वा तत्र इरयोः इति वर्तते रोरि इत्यादिकं कृत्वा इरयोः इति भवति तर्हि द्विवचनं कुतः इति चेत् रे शब्दस्य इति कृते पुनः रे भावः इडागमः पुनः रे भावः भवति इरे इत्यस्य स्थाने रे भावः तदर्थं सूत्रे द्विवचनान्तं निर्दिष्टम् इरयोरिति नाम प्रकृते इडागमसहितः यः इरे इति भवति प्रकृतसूत्रेण च विहितः यः इरे भवति इति अनयोः द्वयोः अपि स्थाने रे इति आदेशः भवतु नाम कार्यमेकम् अतिरिक्तं खलु रे इति आदेशः भवतु इत्येतदर्थं प्रकृते द्विवचनं प्रयुक्तं वर्तते इति अभिप्रायः एतेषां वर्तते व्याख्यायां तु इतोपि चिन्तनं कर्तव्यमिति चिन्तयामि पुनः पठामः किं कथयति ननु चात्र परत्वाद् रेफभावे कृते अनजादित्वात् रोपः प्राप्तः अस्तु तत् सः तु विषयः स्पष्टः अग्रे नन्वेवमपि रेभावस्य एव एवं खलु यथा सूत्रार्थः कः उक्तः इरे इत्येतस्य रे इति आदेशः स्यात् छन्दसि रेभावस्य नन्वेवमपि रेभावस्य एव क्रादिनियमादिडागमः प्राप्नोति इडागमः भवति खलु न च रेभावस्य वैयर्थ्यं रेभावस्य वैयर्थ्यं तु नास्ति कृ सृ प्रभृतिषु चरितार्थत्वादिति आह अत्रेति नाम इडागमं प्रापयति रे भावः इति कथं अत्रेति किमुक्तम् अत्र रे शब्दस्य इति कृते पुनरपि रे भावः कथयति कथं पुनर्लाक्षणिकस्य रे शब्दस्य रे भावः भवति तदाह तदर्थं चेति तदर्थं च सूत्रे द्विवचनान्तं द्विवचननिर्देशात् लक्षणप्रतिपदोक्तपरिभाषा न प्रवर्तते लक्षणप्रतिपदोक्तयोः प्रतिपदोक्तस्यैव ग्रहणम् इति यदि स्यात् तर्हि प्रतिपदोक्तस्यैव रे इत्येतस्य ग्रहणं स्यात् लाक्षणिकस्य न स्यात् तस्यापि ग्रहणं भवतु अतः तस्य स्थाने नाम इरे इत्येतस्य स्थाने अपि रे इति भावः भवतु तदर्थम् अत्र द्विवचनं कृतं वर्तते व्याख्यातुः अनुसारं लक्षणप्रतिपदोक्तपरिभाषायाः बाधनार्थं प्रकृतिद्विवचनप्रयोगः कृतः वर्तते इति ज्ञायमानं वर्तते नाम अत्र द्वित्वकरणस्य अयमभिप्रायः अत्र उच्यमानः वर्तते इति भावः सम्यक्
अस्तु। मूले तु स्पष्टतया उक्तमेव, व्याख्यायां यावत् शक्यं चिन्तनं कर्तुं शक्यते, परन्तु तदेव रेशब्दस्य इटि कृते पुनरपि रे भावः तदर्थञ्च सूत्रम् इडागमे सति इरे इति लभ्यते। यदि रे इति भावः कृतः तस्य स्थाने इडागमः यदि जातः तर्हि दध्रे इति रूपं न भविष्यति खलु। अतः तस्य इटः सहितस्य स्थानेपि रे भावः एव स्यात्, तदर्थं प्रकृते द्विवचनम् इति उक्तं वर्तते इति भावः। सम्यक्। अस्तु, इदानीम् अग्रिमं सूत्रं व्याख्याता न स्पृशन्नस्ति, वयं पश्यामः। सः तत्र पठितं वार्तिकमेव पश्यन् अस्ति। वयम् अग्रिमं सूत्रं पठामः। सदृशमेव सूत्रं तृतीयपर्याये उपस्थितं वर्तते, छन्दस्युभयथा इत्यस्ति। तत्र छन्दसि इति सप्तम्यन्तं भवति, सप्तमी विभक्तेः एकवचनान्तं भवति। उभयथा इति अव्ययपदं भवति। चतुर्थे पादे एव वयं स्मः अधुना। तत्र न भूसुधियोः इति सूत्रात् भूसुधियोः इति अनुवर्तते। अचिष्णुधातुभ्रुवाञ्योर्यङ् इत्यतः अचि इत्यनुवर्तते। अङ्गस्य इति एतस्य सूत्रस्य च अधिकारः प्रकृते वर्तते। सूत्रार्थः उच्यते। भूसुधियोः यण स्यात्, इयङौ च, यण अपि भवति, इयङौ चापि भवतः। पूर्वं तु न भूसुधियोः इत्यनेन निषेधः क्रियते स्म। सुधियौ इत्यादिषु प्रयोगेषु तत्र इयङ् एव भवति स्म, यण न भवति स्म इति। परन्तु प्रकृते तु किं भवति, उभयथापि भवति। नाम यण अपि भवति, इयङौ चापि भवतः इति भावः। सम्यक्। उदाहरणं पश्यामः। वनेषु चित्रं विभ्वं विभुवं वा, उभयमपि भवति। तर्हि विभु इति शब्दात् अम् इति प्रत्ययः। छन्दस्युभयथा इति प्रकृते यण अपि भवति, अपि च उमङादेशोऽपि भवति। उमङादेशपक्षे विभुवम् इति प्रयोगः तत्र अस्माभिः अवगम्यते। उमङादेशाभावपक्षे अर्थात् यणः पक्षे तत्र विभ्वम् इत्येव प्रयोगः तत्र भवति। शुद्ध्यो हव्यमग्ने सुधियो वा, एवमेव अग्रिमः प्रयोगः सुध्यः इति। अयं प्रयोगः ङसि भवति। अतः सुधि ङस्, सुधि अस् यण भवति। सुध्यस् सस्यरुत्तविसर्गे सति सुध्यः इति भवति। हव्यमग्ने सुधियो वा, इयङादेशपक्षे सुधियः इति भवति। अतः उभयथापि अत्र प्रवृत्तिः भवति इति भावः। इदानीं वार्तिकम् अत्र यद्वर्तते तत् प्रतिव्याख्याता इङ्गितं करोति। तन्वादीनां, मूले पश्यामश्चेत् तन्वादीनां छन्दसि बहुलम् इति तत्र दृश्यते वार्तिकं। तन्वादीनाम् इति तनु आदिः येषां ते तन्वादयः, तेषां तन्वादीनां। कः अर्थः व्याख्याता कथयति। बहुलम् इयङादेशः स्यात् छन्दसि, केषां तन्वादिनाम् इति भावः। बहुलप्रवृत्त्या, बहुलस्य च अर्थान् वयं जानीमः। किं कथयति। तन्वं पुषेम इत्येव खलु। तन्वं पुषेम। तनुवं वा, व्याख्याता कथयति। अधातुत्वात् अप्राप्तः उवङ् विधीयते। तनु इति धातुः नास्ति खलु, अत्र शब्दः स्वीकृतः वर्तते, न तु तनुविस्तारे इति। अतः तन्वं पुषेम यण भवति अमि परतः। तनुवं पुषेम उवङि सति अमि परतः, नाम द्विवचने द्वितीयाविभक्तौ एकवचने अम् इति आगच्छति खलु, तद्विषये कथयामि। तनुवं वा। सम्यक्। व्याख्याता कथयति। वा छन्दसि इत्यमि पूर्वत्वाभावे यण। अमि पूर्वत्वं न भवति, यण एव भवति इति भावः। एवं किल। ततः अग्रिमम् उदाहरणं। त्र्यम्बकं त्र्यम्बकम् उभयथापि भवति। तत्र अस्ति खलु सुगन्धिं पुष्टिवर्धनं त्र्यम्बकं यजामहे। त्रीणि अम्बकानि अर्थात् नेत्राणि। अम्बकम् इति नेत्रविषये उच्यते। यस्य असौ त्र्यम्बको रुद्रः इत्युच्यते। अतः
तादृशम् इदं भवति। अत्र त्रि अम्बक इति यणपि भवति, पक्ष इयादेशः अपि भवति, त्र्यम्बकं त्र्यम्बकम् इति उभयथा अपि भवति इति भावः। सम्यक् इति अयम् अत्र कश्चन विशेषः वर्तते। अग्रिमं सूत्रम् इदानीं पठामः। तत्र गमहनजनखसान् लोपः इत्यनेन उपधालोपविधानं पठितं खलु अस्माभिः। तत्र केचन धातवः परिगणिताः। वेदे तु तत्र परिगणितेभ्यः नाम तस्मिन् सूत्रे परिगणितेभ्यः धातुभ्यः अन्ये केचन धातवः तत्र अनुनासिकान्ताः अथवा अननुनासिकान्ताः वर्तन्ते। तेषु अत्र तनि पति एतद्वयं गृहीतं वर्तते। तत्र अपि उपधालोपव्यवस्था अग्रे उच्यमाना वर्तते। सूत्रं भवति तनिपत्योश्छन्दसि इति। तनिपत्योः षष्ठीविभक्तेः द्विवचनान्तं भवति, छन्दसि इति सप्तमीविभक्तेः एकवचनान्तं भवति। तनिश्च पतिश्च तनिपति तयोः तनिपत्योः एवम् अत्र विग्रहः द्रष्टव्यः। छन्दसि इति अस्तु तत्तु उक्तमेव भवतु, इतरेतरयोः द्वन्द्वः इति भवति। प्रकृते गमहनजनखहनखसान् लोपः इत्यनङित्य इति सूत्रात् लोपः इति ङिति इति च अनुवर्तते। ऊदुपधाया गोहः इत्यतः उपधायाः इत्यनुवर्तते। अङ्गस्य इति अधिकारः वर्तते। तनि अपि च पति एतद्धातुद्वयम् इका प्रकृते निर्दिष्टं वर्तते। सम्यक्। ततः सूत्रार्थः द्रष्टव्यः। एतयोः उपधालोपः इति प्रत्यये। सम्यक्। उदाहरणं पश्यामः। वितत्निरे कवयः इत्यस्ति। तनधातुसम्बद्धे सम्बद्धम् उदाहरणमिदं वर्तते। व्याख्याता कथयति तनुविस्तारे लिटः प्रथमपुरुषबहुवचनम् अत्राल्लोपस्य असिद्धत्वेपि अत एकहलमध्यनादेशादेर्लिटि इति एत्वाभ्यासलोपौ न लोपविधानसामर्थ्यात्। सम्यक्। अन्यथा लोपविधानं व्यर्थं खलु स्यात्। अत एत्वाभ्यासलोपौ न भवतः इति भावः। लोपविधाने सति तत्र निमित्तानि यद्यपि लोपाय लभ्येरन् तथापि एत्वाभ्यासलोपौ प्रकृते न भवतः इति भावः। ततः तदेव अत्र वि इति उपसर्गः भवति। तन् इत्यस्मात् लिट् तस्य झ तस्य लिटस्तझयोरेशिरेचित्तेन इरेच् वितन् इरे द्वित्वादिकं कृत्वा तनिपत्योश्छन्दसित्यनेन उपधः भूतस्य अकारस्य लोपः भवति। वितत्न इरे वितत्निरे अत एकहलमध्यनादेशादेर्लिटि अर्थात् एत्वाभ्यासलोपौ न भवतः इति तु साक्षात् तत्र युक्त्या उक्तमेव व्याख्यात्रा। सम्यक्। पतधातोः उदाहरणं पश्यामः। शकुना इव प्रप्तिमेति व्याख्याता कथयति पत्ल् पतने लिटो मसो मस्य इट् नाम लिटः मस् मस्य इडागमः च भवति। सम्यक्। अतः तदेव पत् लिट् पत् मस् तस्य मा इति आदेशः पत् मा इडागमः पत् इम एवं खलु। किम् उदाहरणं पप्तिम वानवः द्वित्वादिकं कृत्वा अभ्यासकार्यं कृत्वा पत् इम तनिपत्योश्छन्दसित्यनेन सूत्रेण अकारस्य लोपः पप्त् इम पप्तिम एत्वाभ्यासलोपस्तु लोपसामर्थ्यान्न भवति इति यथा पूर्वमुक्तं तद्वत्। लोके तु भवति। लोके तु पेतिम इति तत्र उक्तं खलु। भाषायां वितेनिरे पेतिम व्याख्याता कथयति वितेनिरे पेतिमेति भाषायां तद् भाषायां भवति। तत्र एत्वाभ्यासलोपौ भवत एव इति भावः। सम्यक् इति अत्र कश्चन विशेषः। इदानीम् अग्रिमं सूत्रं पश्यामः। घसि भसोः इत्युच्यते।
तत्र सूत्रार्थः अस्ति मूले, क्षन्तव्यं, मूले समग्रं सूत्रमेवं वर्तते, घसि भसोर्हलि च इति। तत्र घसि भसोः षष्ठीविभक्तेः द्विवचनान्तं भवति, हलि इति सप्तम्यन्तं भवति, च इति तु अव्ययं भवति। सम्यक्। घसिश्च भश्च, घसि भसौ तयोः, घसि भसोः इत्येवं विग्रहः भवति। तनिपत्योश्छन्दसि इत्यतः छन्दसि इत्यनुवर्तते। गामा हानजन खनघसान् लोपः ङित्यन इत्यतः ङिति इति लोपः इति च अनुवर्तते। ऊदुपधाया गोहः इत्यतः उपधायाः इत्यनुवर्तते। अङ्गस्य इति अधिकारः वर्तते। घसि इति इकारनिर्देशः वर्तते। ततः सूत्रार्थः अत्र द्रष्टव्यः। च इत्यनेन अचि इत्यस्यापि प्रकृतेः ग्रहणं क्रियते। व्याख्याता कथयति, अनयोः उपधालोपः स्यात् धलादौ अजादौ च ङिति इति। सम्यक्। अचि इत्यस्य समुच्चयः च ग्रहणेन प्रायः चिष्णुधातुर्वाण्योरिवोमित इत्यतः कृतः स्यात् इति चिन्तयामि। यद्यपि सूत्रं दूरे अस्ति, तथापि च ग्रहणसामर्थ्यात् तस्य अत एव अयमर्थः खलु व्याख्यात्रापि क्रियमाणः वर्तते। किम्? अनयोः उपधालोपः स्यात् धलादौ अजादौ च ङिति इति। सम्यक्। काशिकायामपि अयमेव अर्थः दृश्यते। ततः यदुदाहरणं साधनीयमस्ति तत्पूर्वम् अस्माभिः साधितं वर्तते वेदप्रक्रियायामेव, तथापि पुनः अपि पश्यामः। तत्र इदमपि स्मृतमासीत्, यद् घसि भसोर्हलि च इति सूत्रम् अग्रे आगमिष्यति, तत्र पठिष्यामः इति। तत्र कथयति, अदेः क्तिन्, अद् ति बहुलं छन्दसि इति घस्लादेशः, घस्ति उपधालोपे घ्स्ति, उपधालोपे च कृते झलो झलिति सकारलोपः घ्ति, तकारस्य धत्वं धस्य जष्त्वं ग्धि, ततः समानाग्धिः सग्धिः इति समासे कृते समानस्य छन्दस्य मूर्धप्रभृत्युदर्केषु इति सूत्रेण समानस्य सः इति आदेशः भवति इति भावः। अतः सग्धिश्च मे इति सिद्ध्यति। बहुलं छन्दसि इति किञ्चन सूत्रं पूर्वमागतमासीत्, घस्लादेशविधायकं, तत्र इदम् अस्माभिः साधितमासीत् इति अहं स्मरन् अस्मि। सग्धिश्च मे इति तु घसादेशसम्बद्धम् उदाहरणं। बब्धान्ते हरीधानाः इति बब्धाम् इति प्रयोगः अपरः साधनीयः वर्तते। भसभसनदीप्त्योः इति धातुः भवति। तत्र व्याख्याता कथयति, भसेर्लोटिताम् एवं खलु, श्लुः परं नाम शपः श्लुः इति भवति। परं नित्यम् उपधालोपं बाधित्वा बाहुलकात् प्रथमं श्लौ इति द्वित्वं। सम्यक्। तर्हि भस्ताम् इत्यवस्थायां का स्थितिः जायते? भस्भस्ताम् अभ्यासकार्यं बभस्ताम्। ततः उपधालोपसलोपधत्वजस्त्वानि, अर्थात् घसि भसोर्हलि च इत्यनेन उपधालोपः भवति, झलुझलि इत्यनेन सलोपः भवति। बभ्ताम् झषस्थोर्धोधः इत्यनेन तामः तकारस्य धकारः, पूर्वकारस्य झलान् झषन्ति इत्यनेन झलान् झषि इत्यनेन झष्ट्वं भवति। बब्धाम् इति भवति इति भावः इति व्याख्यात्रा लाघवेन सर्वम् अत्र उक्तं वर्तते। सम्यक्। बब्धान्ते हरिधाना हुझल्भ्यो हेर्धिः। अयं तु विषयः अग्रिम उदाहरणसम्बद्धः वर्तते इति भाति। एवं खलु, नाम हुजल्भ्यो हेर्धिः, हि इत्यस्य स्थाने धि इति आदेशः खलु क्रियते। अग्रिमसूत्रेण सह अस्य सम्बन्धः वर्तते। यथा अग्रे यत् सूत्रं पठनीयमस्ति अधुना वैदिकं सूत्रं, तेनापि अत्र हेः स्थाने धि इति आदेशः क्रियते इत्येतदर्थम्। सम्यक्। तर्हि सूत्रं पठामः। व्याख्याता सूत्रं प्रति इङ्गितं करोति। शृणु मूले पश्यामश्चेत् शृणु भ्रूकृभ्यश्छन्दसि इति
दृश्यते सूत्रम्। तत्र शृ शृणु पृ कृ वृभ्यः इति पञ्चमीविभक्तेः बहुवचनान्तं पदं भवति। छन्दसि इति सप्तम्यन्तं सप्तमीविभक्तेः एकवचनान्तं भवति। उझल्भ्यो हेरथिः इति सूत्रात् हेः धिः इति च अनुवर्तते। अङ्गस्य इति अधिकारे इदं सूत्रं भवति। मूले तु सूत्रार्थः स्पष्टः एव इति कृत्वा नोक्तः। व्याख्याता वदति एभ्यः हेर्थिः स्यात्। नाम अत्र तत्र शृ शृ णु पृ कृ वृ एते ये धातवः सन्ति एतेभ्यः परतः विद्यमानस्य हि इत्येतस्य स्थाने धि इति आदेशः भवति इति भावः। शुधीति उदाह्रियते। तत्र आम् क्रमशः उदाहरणानि साधयामः। तर्हि शुश्रवणे शुधि हवम् इत्यस्ति। बहुलं छन्दसि इति शपो लुक् क्व शुधिः इत्यत्र अन्येषामपि दृश्यते इति दीर्घत्वं वा न वा। शुधातोः मध्यमपुरुषे सिप् प्रत्ययः लोटि, ततः शप् अपि भवति, परन्तु बहुलं छन्दसि इत्यनेन तस्य लोपः भवति बहुलग्रहणात्। एवं खलु। व्याख्याता कथयति शुवः शुभावश्च विधानसामर्थ्यात् उतश्च प्रत्ययात् इति न हेर् लुक् दीर्घः पूर्वत्। एवं खलु। हे लुक् भवति, दीर्घश्च पूर्वदेव भवति इति। अपि च प्रकृते विधानसामर्थ्यात् किं विधानं क्रियमाणमस्ति? धि, हे धि इति विधानसामर्थ्यात् उतश्च प्रत्ययात् इति हेर् लुक् इति न हेर् लुक्। नाम हे अत्र लुक् न भवति, दीर्घः पूर्वत् अन्येषामपि दृश्यते इत्यनेन दीर्घः भवति इति भावः। सम्यक्। शृ इति धातुविषये शृ इत्यपि धातुः वर्तते। शृ धातुः श्रवणार्थकः। शृ शृणु एवं खलु। नैव मया किञ्चित् दोषः आचरितः। शुधीति इति अस्ति खलु, तस्य विषयः तु पूर्वमेव समाप्तः सः विषयः। किं कथयति? बहुलं छन्दसि इति शपः लुक् अन्येषामपि दृश्यते इति दीर्घत्वं। तर्हि कथं शुधी इति? एवं खलु। तदेव शु धातोः लोट् मध्यपुरुषस्य एकवचने सि इति भवति। तस्य बहुलं छन्दसि इति शप् आयाति, तस्य लुक् भवति। शुवः शृ च इत्यनेन तत्र शृ इति आदेशः प्रकृते बहुलग्रहणसामर्थ्यादेव न भवति इति। अतः शृ इति तथैव तिष्ठति इति भावः। सेर्यपिच्यतेन सी स्थाने हि शृ हि, तदनन्तरं शृ शृणु पृ कृ वृभ्यश्चन्दसि इत्यनेन सूत्रेण हि स्थाने धि इति भवति। अन्येषामपि इत्यनेन दीर्घे कृतति शुधी इति भवति। सम्यक्। अत्र यः शृ इति वर्तते खलु, सः मूलधातुः वर्तते। तस्य स्थाने शृ इति आदेशः बाहुलकादेव न भवति इति भावः। सम्यक्। बहुलं छन्दसि इत्यत्र बहुलग्रहणं यद् कृतं तद् बाहुलग्रहणसामर्थ्यादेव न भवति इति भावः। अधुना शृणुधि इति। सम्यक्। शृ धातुः भवति। शृणुधि क्षन्तव्य, शृणुधि इति न शृणुधि इति। कथयति शुवः शुभावश्च, शुवः शु च विधानसामर्थ्यात् उतश्च प्रत्ययात् इति न हेर् लुक्। नाम विधानसामर्थ्यादेव प्रकृते शुभावः भवति। कस्य? शु इति धातोः स्थाने। अपि च उतश्च प्रत्ययादिति न हेर् लुक्। नाम हेर् लुक् च न अत्र भवति विधानसामर्थ्यात्। अतः अन्यथा धि इति विधानमेव व्यर्थं खलु स्यात् इति अत्र सम्बध्यते। मया पूर्वं प्रमादात् गतसूत्रे अस्य सम्बन्धः दर्शितः, परन्तु तथा न, प्रकृते सम्बध्यते। सम्यक्। अतः शृणु धि तदेव सी भवति, तस्य हि हे धि विधानं शृणुधि गिरः इत्यत्र हि नाम धि विधाने सति अन्येषामपि
दृश्यते इति दीर्घः पूर्वदेव अत्रापि ज्ञेयः इति भावः। सम्यक् इत्यस्ति कश्चन विशेषः। अग्रे पूर्धीति इति उदाहरणं वर्तते। रायस्पूर्धी पृपालने, यतः अग्रिमः धातुः सूत्रे पृ इत्येव अस्ति खलु। शपः लुक् उदोष्ठपूर्वस्य इत्युक्तं हरिजति दीर्घः पूर्धी वस्तुतः सि भवति, तस्य स्थाने हि भवति, तस्य धि आदेशः प्रकृतसूत्रेण भवति। पूर्धि प्रक्रिया सर्वापि व्याख्यात्रा सूक्ष्मतया उक्तैव। ततः पृ कृ उरुणस्कृधी इत्यस्ति। तर्हि प्रकृते कृधि इति साधनीयं वर्तते। कृ धातोः सि प्रत्ययः शप् भवति, तत्र बहुलग्रहणसामर्थ्यात् उ इति विकरणप्रत्ययः प्रकृते न भवति। शपः अपि बहुलं छन्दसि इत्यनेन लुक् भवति। सि स्थाने हि इति भवति। कृ हि इति जायते। व्याख्याता कथयति नश्च धातुस्थोरुषुभ्यः इति णत्वं क्व उरुणस्कृधि, नाम न स्थाने यः नकारः वर्तते तस्य णत्वं भवति इति भावः। अस्तु, तदतु सूत्रं प्रायः पठनीयम् इति अहं स्मरामि। कः करत् इत्यादिना विसर्जनीयस्य सत्वं क्व उरुणस्कृधि, विसर्गस्य सत्वं भवति इति भावः। प्रकृतसूत्रेण तु शूषुणु इत्यादिना तु हि इत्यस्य स्थाने धी इति आदेशः क्रियते। कृधि इति रूपं जायते। सम्यक्। अग्रे किमस्ति? वृ इति अस्ति धातुः सूत्रे। तस्य उदाहरणं किं प्रदत्तम्? अपावृथि। अपावृथि व्याख्याता कथयति दीर्घः पूर्ववत्, एवं खलु, अन्येषामपि दृश्यते इत्यनेन। तर्हि अप इति पूर्वकात्, अपपूर्वकात् वृधातोः प्रकृते सि तस्य हि तस्य शृणु पृभ्यश्छन्दसि इत्यनेन सूत्रेण धि इति आदेशः जायते। अप इत्यत्र पकारात् परतः विद्यमानस्य अकारस्य दीर्घः भवति। अपाकृधि इति रूपम् अत्र सिद्धं भवति। क्षन्तव्यम्, अपावृधि इति रूपम् अत्र सिद्धं भवति। सम्यक्। अग्रे पश्यामः। व्याख्यात्रा अग्रिमसूत्रविषये किमपि नोच्यमानं वर्तते, वयं पठामः। सूत्रं वर्तते वा छन्दसि। तत्र वा इति अव्ययं भवति, छन्दसि इति प्रथमान्तं, प्रथमाविभक्तेः एकवचनान्तं भवति। तत्र अयं विषयः तृतीयाध्यायस्य वर्तते, षष्ठाध्यायस्य नास्ति। विकल्पेन पित् प्रसङ्गः अत्र उच्यमानः वर्तते। तृतीयाध्यायस्य चतुर्थपादस्य 88तमं सूत्रम्। सम्यक्। तत्र सेर्ह्यपिच्च इत्यस्मात् सूत्रात् सेः हि अपित् एतत् त्रयम् अनुवर्तते। सम्यक्। तत्र कः सूत्रार्थः इति चेत् हिरपिद्वा, नाम सि इत्यस्य स्थाने यः हि इति भवति तस्य विकल्पेन अपित्वं भवति वेदविषये गम्यमाने इति सूत्रस्य अर्थः ज्ञेयः। सम्यक् इति। तदनन्तरं उदाहरणं तु अग्रिमसूत्रे अस्ति। अग्रिमं सूत्रं वयं पठामः। अङितश्च। अधुना पुनः षष्ठं प्रति प्रविष्टः। षष्ठसम्बद्धं सूत्रं पूर्वम् अपठितं तृतीयाध्यायस्थं तत् पठित्वा
छन्दसि अर्थात् वेदे यः हिः सः अपिद् विकल्पेन भवति इति उक्त्वा तस्य फलमग्रे ज्ञास्यते। अङितश्च इति सूत्रम् आरब्धवान् अस्ति। सम्यक्। सूत्रे अङितः इति एकं पदं वर्तते षष्ठीविभक्तेः एकवचनान्तं। च इति अव्ययपदं वर्तते। समीचीनं। तत्र न ङित् अङित् तस्य अङितः इत्येवं विग्रहः। प्रकृते वा छन्दसि इत्यतः छन्दसि इत्यस्य अनुवर्तनं तु नास्ति, ततः नास्ति। गतसूत्रम् अधुनैव पठितं खलु, शृणुकृभ्यश्छन्दसि इत्यतः। सम्यक्। सूत्रार्थः कः? हेः धिः स्यात् इत्युक्तं खलु। नाम अङ्गात् परतः अङित् यः वर्तते ङि, अङित् यः हि, तस्य स्थाने अपि हि धि इति आदेशः भवति वेदविषये गम्यमाने। हेर्धिः स्यात् इत्युक्तं खलु इति अस्ति विशेषः। आम्। रारन्धि इत्यस्ति। रमेर्व्यत्ययेन परस्मैपदं प्रकृते, वस्तुतः रमधातुः आत्मनेपदे इति भावः। शपः श्लुः अभ्यासदीर्घश्च, तर्हि का स्थितिः जायते? रम् तत्र सि, रम् हि, रन् धि वा न वा? व्यत्ययो बहुलम् इत्यनेन परस्मैपदत्वं भवति तावदेव। जुहोत्यादिगणे अयं विषयः अन्तर्भूयते, अतः श्लौ इत्यनेन द्वित्वं भवति। रं रं सि, ररं सि, रारं सि, प्रकृतसूत्रेण धि, रारं धि, एवं खलु। तुजादिनां दीर्घोऽभ्यासस्य इत्यनेन दीर्घादिकं सर्वं भवति अभ्यासस्य। वा छन्दसि इत्यनेन पितः सि इति यः भवति तस्य विकल्पत्वेन अपित्वं भवति। यत् गतसूत्रम् अस्माभिः पठितमेव। व्याख्याता कथयति अभ्यासस्य दीर्घश्च तुजादित्वादिति भावः, तुजादिनां दीर्घोऽभ्यासस्य इति भावः। रारन्धीत्यत्र अनुदात्तोपदेशम् अनतिगुणोत्यादिनाम् अनुनासिकलोपझलिङिति इत्यादिनां मलोपो न हेरङित्वात्, हेः अङित्वात् इति भवति। यतः उक्तं खलु अङितश्च खलु। अङित्वं च तदेव, ङित्वम् अङित्वं च वा छन्दसि इति विकल्पेन पित्वात् लभ्यते। सार्वधातुकमपि अपित् सार्वधातुकं ङितवत् स्यात्। तर्हि यदि पित्वमेव विकल्पेन अस्ति तर्हि ङित्वविकल्पः अपि स्वतः एव लभ्यते इति भावः। सम्यक्। ङितोद्भावः न भवति पित्वपक्षे। सि इत्यस्य स्थाने अङितश्च इत्यनेन धि इति भवति। रारम्धि। नश्चापदान्तस्य झलि इत्यनेन मकारस्य अनुस्वारः, अनुस्वारस्य परसवर्णः इत्यनेन अनुस्वारस्य नकारः भवति। रारन्धि इति सिद्धं भवति। सम्यक्। ततः इति कश्चन विशेषः भवति। अस्तु, अग्रिमं प्रयोगं पश्यामः। यमेः शपो लुग् इति व्याख्याता कथयति। मूले पश्यामः। यमेः शपो लुग् इति किमुक्तम्? आदौ तु रारन्धि प्रयोगः साधितः खलु। रमेर्व्यत्ययेन परस्मैपदं शपः श्लुरभ्यासदीर्घश्च इति विषयस्तु सम्पन्नः। अग्रे अस्ति अस्मे प्रयन्धि। यमेः शपो लुग् इति पश्चात् कथयिष्यति। युयोधि इत्यत्र कथयिष्यति। अस्मे प्रयन्धि। प्रयन्धि इति रूपं साधनीयं। तत्र यं धातुः वर्तते, एवं खलु। यच्छति, प्रयच्छति इति यद्यपि भवति, परन्तु प्र उपसर्गपूर्वकात् प्रकृते यद्यपि प्रयच्छ इति भवेत्, परन्तु वेदे तु प्रयन्धि इति भवति। प्रपूर्वकयमधातोः लोट् तस्य स्थाने सिप् प्रयं सि बहुलं छन्दसि इत्यनेन शपः लुक् वा छन्दसि इत्यनेन सि इत्यस्य विकल्पेन अपित्वं भवति
पितपक्षे सार्वधातुकमपि इत्यनेन यतो तु भावः न भवति इति कृत्वा अङ्गितश्च इत्यनेन सी स्थाने धी इति भवति, प्रयं धी। तदनन्तरं मकारस्य अनुस्वारः, अनुस्वारस्य परसवर्णत्वात् प्रयन्धि इति रूपं सिद्धं भवति इति भावः। व्याख्यात्र एतत् प्रयोगविषयेन चर्चितं, परन्तु अस्माभिः उक्तं सम्यक्। ततः युयोधिजातवेदः इत्यस्ति। तत्र आम्, युयोधि यु इति धातोः यु मिश्रणयोः इति धातुः भवति। व्याख्याता इति यमेः शपो लुक् कथयति बहुलं छन्दसि इत्यनेन एवम् उत्तरत्रापि एवं खलु। व्यत्ययो बहुलम् इत्यनेन विकरणव्यत्ययः भवति, शपः स्थाने श्लु इति भवति। सिप् भवति खलु यु धातोः। वा छन्दसि इत्यनेन पित्सि इत्यस्य विकल्पेन अपित्वं क्रियते। अङ्गितश्चित्यनेन सी स्थाने धी भवति। तद्वित्वादिकं गुणादिकं युयोधि, उकारस्य गुणः भवति युयोधि इति रूपं सिद्धं भवति। यमेः शपो लुकु, यौतेः शपः श्लुः, एवं खलु। नाम तत्र प्रयन्धि इत्यत्र यमेः शपः लुक्, नाम यमेः तु शपः लुक् अत्र अस्ति, यौतेः शपः श्लुः। यौति यः वर्तते न युमिषणामिषणयोः, तस्य च शपः श्लुः प्रकृते जातः वर्तते, एवं खलु। बहुलं छन्दसि इत्यनेन तद् बहुलग्रहणसामर्थ्यादेव इदं भवति इति भावः। एवमुत्तरत्रापि इति अस्ति। अग्रिमसूत्रं व्याख्याता नैव स्पृशति, अतः वयं पठामः। सूत्रं भवति मन्त्रेष्वाज्ञादेरात्मनः इति। मन्त्रेषु इति सप्तमी विभक्तेः बहुवचनान्तं भवति। आङि इति सप्तमी विभक्तेः एकवचनान्तं भवति। आदेः इति षष्ठ्यन्तं भवति। आत्मनः इत्यपि षष्ठ्यन्तं भवति। आतो धातोः षष्ठाध्यायस्य चतुर्थे पादे एव स्मः। आतो धातोः इत्यतः आतः इत्यनुवर्तते। अल्लोपोनः इत्यतः तत्र लोपः इति एकदेशत्वेन अनुवर्तते। भस्य अङ्गस्य इत्यनयोः च अधिकारः प्रकृते वर्तते। तत्र कः सूत्रार्थः इति चेत् मूले उक्तम् आत्मन् शब्दस्यादेः लोपः स्यात् आङि, एवं खलु न वा। भस्य अङ्गस्य इत्यपि अनुवर्तते खलु, अतः भसंज्ञकः यः आत्मन् शब्दः तस्य आद्यस्य आ इति वर्णस्य लोपः भवति। कदा? आङ् इति परतः अपेक्षितः तदा। किमुदाहरणं? त्मना देवेषु इत्यस्ति। त्मना देवेषु, एवं खलु। आङि परतः कुतः तर्हि? नाम प्रकृते आङ् नाम तृतीयाविभक्तेः एकवचनान्तमत्र, तस्यापि आङ् इति संज्ञा वर्तते खलु। त्मनादेषु नाम आत्मन इत्यस्मात् टा इति भवति, यत् आत्मन आ। न देवेषु, देवेषु इत्यस्य तु रूपसिद्धिः स्पष्टैव। मन्त्रेष्वाज्ञादेरात्मनः इत्यनेन आत्मन इत्येतस्य आ इति लोपे सति त्मना इत्येव अवशिष्यते। मन्त्रेष्वाज्ञादेरात्मनः। बहुत्र वेदे एतादृशः प्रयोगः कृतः दृश्यते, यत्र आत्मन् इति शब्दस्य आ इति नैव दृश्यते। अत्र सातत्यगमने इति धातोः औणादिके मनिणि अर्थात् मनिण् इति प्रत्यये कृते सति आत्मन् इति शब्दः सिद्धः भवति। तत्र आ इति इत्येतस्य लोपः एतेन सूत्रेण वेदे क्रियते इति भावः। एवं खलु। मन्त्रेषु इति एवं नाम वेदेषु इति भावः।
इति एतत् सूत्रगतः विशेषः भवति। अग्रिमं सूत्रम् अधुना पठामः। व्याख्याता इङ्गितं करोति विभाषर्जोः। वस्तुतः मूले सूत्रं भवति विभाषर्जोश्छन्दसि इति। तत्र विभाषा इति प्रथमान्तं भवति, प्रथमाविभक्तेः एकवचनान्तं भवति। ऋजोः इति ऋजुशब्दस्य षष्ठीविभक्तेः एकवचनान्तं भवति। छन्दसि इति सप्तम्यन्तं भवति। रऋतो हलादेर्लघोः इत्यतः रऋतः ऋतः इत्यनुवर्तते। तुरिष्ठे मेयस्सु इत्यस्मात् इष्ठमेयस्सु इति अनुवर्तते। भस्य अङ्गस्य इत्यनयोः च अधिकारः प्रकृते भवति। व्याख्याता तदेव कथयति। रऋतो हलादेर्लघो इत्यतः रऋत इति तुरिष्ठिमेयस्सु इति च तदाह ऋतस्थाने इत्यादि मूलसूत्रार्थः द्रष्टव्यः। किं कथयति? ऋतः स्थाने इत्यादि ऋजुशब्दस्य ऋतः स्थाने रः स्याद्वा इष्ठे मेयस्सु इति। एवं खलु? ऋजुशब्दस्य यः ऋवर्णः तस्य स्थाने र इति आदेशः विकल्पेन भवति। इष्ठन् अथवा इमनिच् अथवा ईयसुन् इति प्रत्ययः परतः भवति यदि तदा सम्यक् इत्यस्ति अत्र कश्चन विशेषः। ततः अग्रे पश्यामः। उदाहरणं त्वं रजिष्ठम् अनुनेषि रजिष्ठं वा। एवं खलु? व्याख्याता अग्रिमसूत्रं प्रति गतः। तर्हि प्रकृते उदाहरणद्वयं विकल्पेन र इति आदेशस्य विकल्पेन उदाहरणं रजिष्ठं ऋजिष्ठम् इति। ऋजुशब्दात् अतिशायने तमभिष्ठनौ इत्यनेन सूत्रेण इष्ठन् इति प्रत्ययः भवति। ऋजु इष्ठ विभाषोर्जोश्छन्दसि इत्यनेन सूत्रेण ऋजु इति शब्दस्य यः ऋ इति वर्णः वर्तते तस्य स्थाने र इति आदेशः रजु इष्ठ। टेः इत्यनेन उकारस्य लोपः भवति। रजिष्ठः स्वादिकार्ये कृते सति रजिष्ठः इति रूपं सिद्धं भवति। यस्मिन् पक्षे इदं रत्वं न भवति तस्मिन् पक्षे तु ऋजिष्ठम् इत्येव प्रयोगः भवति इति अत्र भावः, अर्थः अवगन्तव्यः सम्यक्। एतावानेव अत्र विशेषः भवति। अग्रिमं सूत्रं प्रति व्याख्याता इङ्गितं करोति ऋत्व्य। मूले सूत्रं पश्यामश्चेत् ऋत्व्यवास्त्वमाद्भिहिरण्ययानि छन्दसि इति वर्तते सूत्रं। सम्यक्। तत्र ऋत्व्यवास्त्वमाद्भिहिरण्ययानि इति प्रथमाविभक्तेः बहुवचनान्तं पदं भवति। छन्दसि इति सप्तमीविभक्तेः एकवचनान्तं भवति। प्रथमस्य पदस्य विग्रहं पश्यामः। ऋत्व्यञ्च वास्त्व्यञ्च वास्त्वञ्च माद्भिश्च हिरण्यञ्च ऋत्व्यवास्त्वमाद्भिहिरण्यानि। सम्यक्। छन्दसि इति सप्तमीविभक्तेः एकवचनान्तम् उक्तमेव। एवं खलु? मूले किमुच्यते? ऋतौ साक्षात् उदाहरणानि एव उच्यमानानि सन्ति। सूत्रार्थः कः? छन्दसि अर्थात् वेदे ऋत्व्यं वास्त्व्यं वास्त्वं माद्भिः हिरण्ययम् एतेषां शब्दानां निपातनं क्रियते इति भावः। सम्यक्। प्रथमशब्दः कः? ऋतौ भवं ऋत्व्यं। व्याख्याता कथयति ऋतुशब्दाद्यति वास्तुशब्दात् अणि यति च यणादेशः निपात्यते। क्व? ऋत्यं वास्त्व्यम् इति भावः। तर्हि प्रकृते तत्र ऋतौ भवं ऋत्व्यवास्तु इत्यनेन तद् यत् प्रत्ययस्य निपातनं क्रियते। यजिभम् इत्यनेन भत्वं भवति। ओर्गुणः इत्यनेन गुणः प्राप्तः भवति। परन्तु प्रकृतसूत्रेणैव यण् वकारः वकाररूपः यणपि अत्र निपात्यते। अतः ऋत्व्य विभक्तिकार्ये कृते सति ऋत्व्यम् इति भवति। वास्तुशब्दात् अणि नाम सः अणप्रत्ययः अपि अत्रैव भवति। वास्तुनि भवं वास्त्व्यं वास्त्व्यं वास्त्वं च
एवं खलु? तर्हि तत्र शब्दद्वयमस्ति खलु सूत्रे, वास्त्व्यं वास्त्वम्। अपि च व्याख्याता व्याख्यात्रा किम् उक्तं? वास्तुशब्दाद् अणियति च, नाम अणपक्षे यत् पक्षे वास्त्व्यं, यत् अणपक्षे वास्त्वम् इति भावः। प्रकृतसूत्रेणैव निपातनम्। वास्त्व माध्वी इत्यस्ति, मधुशब्दात् अणिस्त्रियां यणादेशो निपात्यते, एवं खलु? तत्र मधु इति शब्दात् ऋत्वे वास्त्वे इत्यादि सूत्रात् अणप्रत्ययः स्त्रीत्वविवक्षायां ङीयं भवति। मधु अ इ आदिवृद्धिः, माधु अ इ यण् भवति, माध्व अ इ माध्व इ यस्य च माध्व इ माध्वी माध्यौ माध्यः। अतः तदेव स्पष्टमुक्तं मूले, मधुशब्दाद् यणि स्त्रियां यणादेशः निपात्यते, माध्वीर्नसन्त्वोषधीः, प्रसिद्धं वेदवाक्यं, वेदमन्त्रांशः प्रसिद्धः अयम्। अतः अयं च शब्दः अत्र निपातनात् साधयति ग्रन्थकारः। हिरण्ययम् इत्यपि अस्ति खलु? व्याख्याता मूले कथयति, हिरण्ययशब्दात् विहितस्य मयटः मशब्दस्य लोपः निपात्यते। हिरण्यमय, एवं खलु? मशब्दस्य लोपः कृतः चेत् हिरण्यय, हिरण्यय, हिरण्ययेन सविता रथेन, प्रसिद्धमस्ति उदाहरणं। व्याख्याता कथयति, मशब्दस्येति, तस्य असिद्धत्वात् यस्येति इति लोपो न। नाम मशब्दः यः लोपितः सः असिद्धः। कुतः? तदेव असिद्धवदत्राभात्। अतः यस्येति इत्यपि न शङ्कनीयं। मय इति आसीत्, म इति लुप्तः, अतः य इति अवशिष्टं, यजादिप्रत्ययः परतः भवति, अतः यलोपः स्यात् इति न शङ्कनीयं। कुतः? असिद्धवदत्राभात्। अग्रे वदति, अकृसार्वधातुयोर्दीर्घः इति दीर्घस्तु अङ्गवृत्तपरिभाषया वारणीयः इति कथयति। अङ्गवृत्तपरिभाषाविषये अस्माभिः पूर्वं श्रुतं वर्तते। कथयति, यद्वा मकारमात्रस्य लोपः इति, ततः यस्य इति लोपे कृते प्रत्ययाकारस्य श्रवणम् इति षष्ठोऽध्यायः। नाम प्रकारान्तरेण हिरण्य इत्यत्र अकारस्य उपस्थितिः साधिता वर्तते ग्रन्थकारेण इति भावः। सम्यक्। इति षष्ठोऽध्यायः, षष्ठः अध्यायः अत्र सम्पन्नः भवति। एवञ्च प्रकृतसूत्रमपि ऋत्वे वास्त्वे वास्त्वमाध्वी हिरण्ययानि छन्दसि इति सूत्रगतः विशेषः अपि अत्र सम्पन्नः भवति। अद्यतनपाठम् अत्रैव उपसंहरामः। अग्रिमपाठे पुनः उपस्थिताः भविष्यामः। मङ्गलं कुर्मः। मुनित्रयं नमस्कृत्य सूक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। श्रौत्रार्हन्ति च नैर्गुण्यैर्महर्षिभिरहरतिवन्तोष्टूयमानोऽप्यगुणो विभुर्विजयतेतरां। पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्ययात् कथ्यन्ते तृतीयाध्यायगोचराः। एवञ्च अस्माकं क्रमे वैदिकप्रक्रियायाः षष्ठस्य अध्यायस्य अन्तिमः पञ्चम एष पाठः सम्पन्नतां गतः। अग्रिमे पाठे अग्रिमम् अध्यायं सप्तमम् अध्यायं स्वीकृत्य पुनः उपस्थिताः भविष्यामः। नमः सर्वेभ्यः श्रोतृभ्यः भवद्भ्यः।